हरि ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये आपतापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं दुषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम् मनोज्जवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयुधमुख्यं श्रीरामदूतं शिरसा नमामि कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् अथ वाल्मीकि रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तपञ्चाशरसर्गः। दीपं स्वातीहंस विलोलितं वातसंघ अथ सप्तपञ्चाशः सर्गः। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिष्यश्रवणकादम्बमभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातीहंस विलोलितं वातसङ्घातजातोर्मिचन्द्रांशुशिशिराम्बुमत् भुजङ्गयक्षगन्धर्वप्रबुद्धकमलोत्पलम् हनुमान् मारुतगतिर्महानौरिवसागरम् अपारमपरिश्रान्तः पुक्लुवे गगनार्णवम् ग्रसमान इवाकाशं ताराधिपमिवोल्लिखन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलम् मारुतस्यात्मज श्रीमान् कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च हरितारुणवर्णानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रघनापन्नगोचरो धवलाम्बरः दृश्यादृश्यतनुर्वीरः तदा चन्द्रायतेऽम्बरे तार्क्ष्यायमाणो गगने बभासे वायुनन्दनः धारयन्मेघवृन्दानि निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीमभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरम् पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् ज्यामुक्त इव नाराचो महावेगोऽभ्युपागतः स किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननाद हरिपुङ्गवः स पूरयामास कपिर्दिशो दश समन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूलो लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णचरिते पथि फलतीवास्य घोषेण गगनं सार्कमण्डलम् ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्ठिताः शूरा वायुपुत्रदिदृक्षवः महतो वातनुन्नस्य तोयदस्येव गर्जितं शुश्रुवुस्ते तदा घोषमूरुवेगं हनूमतः ते दीनमनसः सर्वे शुश्रुवुः काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमम् निशम्य नदतो नादं वानरास्ते समन्ततः
बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवान् स हरिश्रेष्ठः प्रीतिसंहृष्टमानसः उपामन्त्र्य हरीन् सर्वानिदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान् नात्र संशयः न ह्यस्याकृतकार्यस्य नाद एवं विधो भवेत् तस्य बाहूर्वेगञ्च निनादञ्च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः तेन गाग्रान्नगाग्राणि शिखरात् शिखराणि च प्रहृष्टाः समपद्यन्त हनूमन्तं दिदृक्षवः ते प्रीताः पादपाग्रेषु गृह्य शाखाः सुनिष्ठिताः वासांसीव प्रशाखाश्च समाविध्यन्त वानराः गिरिगह्वरसंलीनो यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमभ्रगणसङ्काशमापतन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्थुः प्राञ्जलयस्तदा ततस्तु वेगवांस्तस्य गिरेर्गिरिनिभः कपिः निपपात महेन्द्रस्य शिखरे पादपाकुले हर्षेणापूर्यमाणोऽसौ रम्ये पर्वतनिर्झरे छिन्नपक्षैवाकाशात् पपात धरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजम् हनुमांस्तु गुरून् वृद्धान् जाम्बवत्प्रमुखांस्तदा कुमारमङ्गदञ्चैव सोमन्दत महाकपिः सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः दृष्टा सीतेति विक्रान्तः संक्षेपेण न्यवेदयत् निशसाद च हस्तेन गृहीत्वा वालिनः सुतं रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीद्धृष्टस्तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा रक्ष्यमाणा सुघोराभिराक्षसीभिरनिन्दिता एकवेणीधरा बाला रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिना कृशा ततो दृष्टेति वचनं महार्थममृतोपमम् निशम्य मारुतेः सर्वे मुदिता वानराभवन् श्वेडञ्चन्ये नदञ्चन्ये गर्जन्चन्ये महाबलाः चक्रुः किलिकिलामन्ये प्रतिगर्जन्ति चापरे केचिदुच्छ्रितलाङ्गूलाः प्रहृष्टाः कपिकुञ्जराः अञ्चितायतदीर्घाणि लाङ्गूलानि प्रविव्यधुः अपरे च हनूमन्तं वानरावारणोपमम् आप्लुत्य गिरिशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनूमन्तमङ्गदस्तमधाब्रवीत् सर्वेषां हरिवीराणां मध्ये वचनमुत्तमम् सत्त्वे वीर्येण ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः अहो स्वामिनि ते भक्तिरहो वीर्यमहो धृतिः दिष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्ष्यति काकुत्स्थः शोकं सीतावियोगजम् ततोऽङ्गदं हनूमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता भेजिरे विपुलाः शिलाः श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्थुः प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यथा हनूमता कीर्तिमता यशस्विना तथाङ्गदेनाङ्गदबद्धबाहुना मुदा तदाध्यासितमुन्नतं महन्महीधराग्रं ज्वलितं श्रियाभवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 57 सर्गः।
अथ अष्टपञ्चाशः सर्गः। ततस्तस्य गिरेः शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयो जग्मुरुत्तमाम्। तं ततः प्रीतिसंहृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तमपृच्छदनिलात्मजम्। कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते, तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः। तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे, श्रुतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम्। यश्चार्थस्तत्र वक्तव्यो गतैरस्माभिरात्मवान्, रक्षितव्यञ्च यत्तत्र तद्भवान् व्याकरोतु नः। स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः, प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत। प्रत्यक्षमेव भवतां महेन्द्राग्रात् क्षमाप्लुतः, उदधेर्दक्षिणं पारं काङ्क्षमाणः समाहितः। गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवत्, काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरम्। स्थितं पन्थानमावृत्य मेने विघ्नं च तं नगम्, उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमम्। कृता मे मनसा बुद्धिर्भेत्तव्योऽयं मयेति च, प्रहतञ्च मया तस्य लाङ्गूलेन महागिरेः। शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रधा, व्यवसायञ्च तं बुद्ध्वा सहोवाच महागिरिः। पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव, पितृव्यं चापि मां विद्धि सखायं मातरिश्वनः। मैनाकमिति विख्यातं निवसन्तं महोदधौ, पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः। छन्दतः पृथिवीं चेरुर्बाधमानाः समन्ततः, श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः। चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः, अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना। मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे, रामस्य च मया साक्ष्ये वर्तितव्यमरिन्दम। रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः। एतच्छ्रुत्वा वचस्तस्य मैनाकस्य महात्मनः, कार्यमावेद्य तु गिरेरुद्यतं च मनो मम। तेन चाहमनुज्ञातो मैनाकेन महात्मना, स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता। शरीरेण महाशैलः शैलेन च महोदधौ, उत्तमं जवमास्थाय शेषं पन्थानमास्थितः। ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि, ततः पश्याम्यहं देवीं सुरसां नागमातरं। समुद्रमध्ये सा देवी वचनं मामभाषत, मम भक्षः प्रदिष्टस्त्वममरैर्हरिसत्तम। अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे। एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः, विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयम्। रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनम्, लक्ष्मणेन सह भ्रात्रा सीतया च परं तपः। तस्य सीता हृता भार्या रावणेन दुरात्मना, तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात्। कर्तुमर्हसि रामस्य साहाय्यं विषये सती, अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम्। आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते।
एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणानुरूपं च व्यारितं च मुखं तया तद्दृष्ट्वा व्यारितं चास्यं ह्रस्वं च करवं वपुः तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गुष्ठमात्रकः अभिपत्याशु तद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मे पहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गगने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिः शोचता पातिता मया ततोद्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनम् क्वासि गन्ता महाकायक्षुधिताया ममेप्सितः भक्षः प्रीणय मे देहं चिरमाहारवर्जितम् बाढमित्येव तां वाणीं प्रत्यगृह्णामहं ततः आस्य प्रमाणादधिकं तस्याः कायमपूरयम् तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां साधु बुबुधे मम वादिकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपातलवणाम्भसि मया पर्वतसङ्काशा निकृत्तहृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमात्यैकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरं प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघनसन्निभा अट्टहासं विमुञ्चन्ती नारीकाप्युत्थिता पुरः जिघांसन्तीं ततस्तां तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरनिर्जिता विक्रमेण ते यस्मात् तस्माद् विजेतासि सर्वरक्षांस्य शेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तः पुरगतो न चापश्यं सुमध्यमाम् ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य न पारमुपलक्षये शोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमम् सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशुपापादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीमुपवासकृशाननां
तदेकवासः संवीतां रजोध्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां मांस्यशोणितभक्षाभिर्व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः एकवेणीधरा दीना भर्तृचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चिन्मृगशावाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहला शब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीव गहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तं देशं समनुप्राप्ता यत्र सीता भवस्थिता तद्दृष्ट्वाधवरारोहा सीता रक्षो महाबलं सङ्कुच्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिराः प्रपतितो बहुमन्यस्व मामिति यदि चेत्त्वं तु दर्पान्मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव एतच्छ्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमम् राक्षसाधमरामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथं न पतिता तव किञ्चिद्वीर्यं तवानार्ययो मां भर्तुरसन्निधौ अपहृत्यागतः पापतेनादृष्टो महात्मना न त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे यज्ञीयः सत्यवादी चरणश्लाघी च राघवः जानक्या परुषं वाक्यमेव मुक्तो दशाननः जज्वाल सहसा कोपाच्चितास्थैव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धस्त्रीभिर्हाहाकृतं तदा स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरामण्डोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रम देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्य सहसा नीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भर्त्सयामासुर्वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्थकम् वृथा गर्जितनिश्चेष्टा राक्षस्यः पिशिताशनाः रावणाय शिशंसुस्ताः सीताध्यवसितं महत् ततस्ताः सहिताः सर्वा निहताशा निरुद्यमाः परिक्षिप्य समन्तात्तां निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशिशोच सुदुःखिता तासां मध्यात् समुत्थाय त्रिजटा वाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति
जनकस्य आत्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसाञ्च विनाशाय भर्तुरस्याजयाय च अलमस्मात् परित्रातुं राघवाद्राक्षसीगणम् अभियाचाम वैदेहीम् एतद्धि मम रोचते यस्याह्येवं विधः स्वप्नो दुःखितायाः प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंश्यस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वं केन कथञ्चेह प्राप्तो वानरपुङ्गव का च रामेण ते प्रीतिस्तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्यहमप्यब्रुवं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषौ व्याघ्रः श्रीमान् दाशरथिः स्वयम् अङ्गुलीयमभिज्ञानमदात्तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवि किङ्करवाण्यहम् रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयत्विति प्रणम्य शिरसा देवी महमार्यामनिन्दितां राघवस्य मनोह्लादमभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येन महाबाहू रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोहा मणिप्रवरमद्भुतं प्रायच्छत्परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्राममिहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरा उपेयातां तथा कुरु यद्यन्यथा भवेदेतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्स्थो म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायस्तदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्वियं प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणायाचचक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबल दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा भृशदुर्जयाः राक्षसाः किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेण निषूदितम् तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः
निहतञ्च महत्सैन्यं रावणाय च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमम् तत्रस्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स वै विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तं महाबलसम्पन्नं राक्षसं रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगम् तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसादनम् मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वानेवाभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलम् बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरी पुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेषयम् तमक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेश सुसंक्रुद्धो बलिनं युद्धदुर्मदम् तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमम् महतापि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविशक्यं हि मां बुद्ध्वा स्वं बलं चावमर्दितम् ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधम् तत्सर्वं च मया तत्र सीतार्थमिति जल्पितम् अस्याहं दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्य उरसः पुत्रो वानरो हनुमानहम् रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः सुग्रीवश्च महातेजाः स त्वां कुशलमब्रवीत् धर्मार्थकामसहितं हितं पथ्यमुवाच च वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वधं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण महाप्रभुः चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतः स प्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनात्विह तेन प्रस्थापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमानीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विधमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वामाहेत्यभिहितो मया मामैक्षत ततः क्रुद्धश्चक्षुषा प्रदहन्निव तेन वध्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूलत्यज्यतामेष निश्चयः
राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया दूतवध्या न दृष्टा हि राजशास्त्रेषु राक्षस दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्यातुलविक्रम विरूपकर्णं दृष्टं नवधोऽस्तीति शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दक्ष्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समं ततः वेष्टितं शणवल्कैश्च जीर्णैः कार्पासजैः पटैः राक्षसाः सिद्धसन्नाहास्ततस्ते चण्डविक्रमाः तदा दह्यन्तमे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैर्यन्त्रितस्य च राक्षसैः ततस्ते राक्षसाः शूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थस्थितः पुनः आयसं परिघं गृह्य तानि रक्षांस्य सूदयं ततस्तन्नगरद्वारं वेगेनाप्लुतवानहम् पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिव प्रजाः विनष्टा जानकी व्यक्तं नः च दग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य हि महत्कार्यं मयेदं वितथीकृतम् इति शोकसमाविष्टश्चिन्तामहमुपागतः अथाहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयोदं तभाषिणाम् ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतां गिरम् अदग्धा जानकीत्येवं निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वाताः सुरभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवताञ्चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यथावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 58 सर्गः। अथ 59तमः सर्गः। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरम् सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः तपसा धारयेल्लोकान् क्रुद्धो वा निर्दहेदपि सर्वथाति प्रवृद्धोऽसौ रावणो राक्षसाधिपः तस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती जनकस्यात्मजा कुर्यात् यत्क्रोधकलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाहरीन् अस्मिन्नेवं गते कार्ये भवताञ्च निवेदिते न्याय्यं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं
किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वधिष्यामि सहोदरयुतं युधि ब्राह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे तान्यहं विधमिष्यामि हनिष्यामि च राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मे ऋणद्धितम् मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणे हन्यात् किं पुनस्तान्निशाचरान् सागरोऽप्यतियाद्वेलां मन्दरः प्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनी सर्वराक्षससङ्घानां राक्षसाये च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतः कपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽप्यवशीर्येत किं पुनर्युधि राक्षसाः स देवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं स्यंसतद्विविधस्य वा अश्विपुत्रौ महाभागा वेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि ऋणाजिरे पितामहवरोत्सेकात् परमं दर्पमास्थितौ अमृतप्राशिना वेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावध्यत्वमतुलमनयोर्दत्तवान् पुरा वरोत्सेकेन मत्तौ च प्रमथ्य महतीं च मूं सुराणाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेव हि संक्रुद्धौ सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्तात् शिंशुपावृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्दरे तदेकवासः संवीता रजोध्वस्ता तथैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरादीना भर्तृचिन्तापरायणा अधस्यय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चिन्मृगशावाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्थं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं समहात्मा कृतागसं निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 59तमः सर्गः। अथ 60तमः सर्गः।
तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषत अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिराघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिः ख्यातविक्रमैः न हि नः प्लवरे कश्चिन्नापि कश्चित् पराक्रमे तुल्यः सामरदयित्येषु लोकेषु हरिसत्तमाः तेष्वेवं हतवीरेषु राक्षसेषु हनोमता किमन्यदत्र कर्तव्यं गृहीत्वा यामजानकीम् तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्थवदर्थवित् न तावदेषामतिरक्षमानो यथा भवान् पश्यति राजपुत्र यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 6तमः सर्गः। स्वस्ति प्रजाप्त परिपालयन्तां न्यायेन मार्गेण महिमयीं च गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्ति पृथिवी सस्यशालिनी तेषोऽयं शोभिरहितो ब्राह्मणाः सन्तु निर्भयाः लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषाम् इन्दिवरश्यामो हृदयस्थो जनार्दनः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः मंगलम कौसलेन्द्राय महनीय गुणाब्दये चक्रवर्ती तनूजाय सर्वभौमाय मंगलम कायेन वाचा मनसेन्द्रियै वा बुद्ध्यात्मना मनुष्कृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। हरि ओम्।